श्रीमद्भागवत महापुराणं पंचमस्कंदः अथ तृतीयोऽध्यायः। ஐந்தாவது ஸ்கந்தம் மூன்றாவது அத்தியாயம். மன்னன் நாபியின் சரிதம். ஸ்ரீசுக உவாச்ச நாபிः अपत्यकामः अप्रजया मेरुदेव्या भगवन्तं यज्ञपुरुषम् अवहितात्मा अयजत तस्य हवावश्रद्धया विशुद्धभावेन यजतः प्रवर्ग्येषु प्रचरत्सु द्रव्यदेशकालमन्त्र ऋत्विग्दक्षिणाविधानयोगोपपत्त्या दुरधिगमोऽपि भगवान् भागवतवात्सल्यतया सुप्रतीक आत्मानम् अपराजितं निजजनाभिः प्रेतार्थविदित्सया गृहीतहृदयः हृदयङ्गमं मनोनयनानन्द अवयवाभिरामम् आविश्चकार अतः तम् आविष्कृतभुजयुगलद्वयं हिरण्मयं पुरुषविशेषं कपिशकौशेयां भरतरमुरसि विलसत् श्रीवत्सललामं धरवरवनरुह वनमालाचूर्यमृतमणि गदादिभिः उपलक्षितं स्फुटकिरणप्रवरमुकुटकुण्डलकटिक कटिसूत्रहारकेयूरनूपुराति अङ्गभूषणविभूषितं ऋत्विक्सदस्य गृहपतयेदना इव उत्तमतनम् उपलभ्य सबहुमानम् अर्हणेन अवनतशीर्षान उपतस्तुः। ऋत्विजः ऊचुः अर्हसि मुहुरर्हत्तमम् अर्हणम् अस्माकम् अनुपतानां नमो नमः इति ये तावत्सद् उपशिक्षितं कोऽर्हति पुमान् प्रकृतिगुणव्यतिकरमतिः अनीश ईश्वरस्य परस्य प्रकृतिपुरुषयोर्अर्वाक्तनाभिर्नामरूपाकृतिभिरूपनिरूपणम् सकलजननिकाय वृजिननिरसन शिवतमप्रवरगुणगणैः एकदेशकथनादृते परिजनानुरागविरचितशबलसंशब्दसलिल सितकिसलय तुलसिका दूर्वाङ्गुरैः अपि संभृतया सपर्यया किल परमपरितुष्यसि अथानयापि न भवत इज्यय उरुभारभरया समुचितम् अर्थम् इह उपलभामहे आत्मनि एव अनुसवनमञ्जसा व्यतिरेकेन भो भूयमान अशेषपुरुषार्थस्वरूपस्य किन्तु नाताशिष आशासानानाम् एतत् अभिसम्रादनमात्रं भवितुम् अर्हति तद्यथा बालिशानां स्वयमात्मनः श्रेयः परमविदुषां परमपुरुषप्रकर्षकरुणया स्वमहिमानं च अपवर्गाज्ञम् उपकल्पयिष्यन् स्वयं नापचित एव इतरवतिहोपलक्षितः अतायाम् एव वरो ह्यर्हत्तम यर्हि बर्हिषि राजर्षेः वरदर्शभो भवान् निजपुरुषे क्षणविषय आसि असङ्गनिशितज्ञानानलविधूताशेषममलानां भवत् स्वभावानाम् आत्मा रामानां मुनीनाम् अनवरत परिगुणितगुणगण परम मंगलायन गुणगण कथनोऽसि अथ कञ्चित् स्खलनक्षुत्
पतनजृम्भनदुरवस्थानादिषु विवशानां न स्मरणाय ज्वरणमरणदशायामपि सकलकश्मलनिरसनानि तव गुणकृतनामधेयानि वचनगोचराणि भवन्तु। किञ्चायं राजर्षिः अपत्यकामः प्रजां भवादृशीम् आशासान ईश्वरमाशिषां स्वर्गापवर्गयोरपि भवन्तम् उपधावति प्रजायाम् अर्थप्रत्ययेयो धनदमिव अधनः फलीकरणम्। को वा इह ते पराजितो अपराजितया मायया नवसितपदव्या नावृतमतिर्विषयविशरया नावृतप्रकृतिरनुपासितमहच्चरणः यदुह वाव तव पुनः अधप्रकर्तरिह समाहूतस्तत्रार्धधियां मन्दानां नः तद्यद्देवहेलनं देवदेवार्हसि साम्येन सर्वान् प्रतिवोढुम् अविदुषाम्। श्रीशुक उवाच इति निकदेन अभिष्टूयमानो भगवान् अनिमर्षसभोः वर्षधराभिवादितः अभिवन्दितच्चरणसदयमिदमाह। श्रीभगवानुवाच अहो बदाहमृषयो भवद्भिः अवितदगीर्भिर्वरमसुलभम् अभियाचितो यद् अमुष्यात्मजः मया सदृशः भूयातिति ममाहमेवाभिरूपः कैवल्याद् अधाभिब्रह्मवादो नः वृषा भवितुमर्हति ममैव हि मुखं यद्विजदेवकुलं तत आग्नेयद्रियेंश कलय अवतरिष्यामि आत्मतुल्यम् अनुपलभमानः। श्रीशुक उवाच इति निशामयन्त्या मेरुदेव्याः पतिम् अभिधाय अन्तर्दधे भगवान् बर्हिषि तस्मिन्नेव विष्णुदत्त भगवान् परमर्षिभिः प्रसादितः नाभेः प्रियचिकीर्षया तदवरोधायने मेरुदेव्यां धर्मान् दर्शयितुकामः वातरशनानां श्रमणानां ऋषीणाम् ऊर्ध्वमन्तीनां शुक्लया धनुव अवततार। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे नाभिचरिते ऋषभावतारो नाम तृतीयोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।